सर्व वेदांत सिद्धांत गोचरम तम गोचरम गोविंदम परमानंदम सद्गुरुं प्रणतोष्म्यहम्। आदरणीयाः आचार्याः मम सर्वाणि मित्राणि च अस्य सदनस्य मतम् अस्ति यत् उत्तरोपनिवेशिक राष्ट्रवादः नूतन साम्राज्यवादी संरचनानां जनकः वर्तते। महोदय, यतोहि अहं पक्षस्य वक्ता अस्मि, अत एव यानि प्रमुखपदानि एतस्मिन् विषये वर्तन्ते तर्हि अहं तानि पदानि व्याख्यास्यामि। महोदय, औपनिवेशिकः अर्थात उपनिवेशस्य को अर्थः नाम अस्ति एकेन प्रभुत्वसम्पन्नदेशेन अन्यदेशे नियन्त्रणं, पुनश्च तस्य एव देशस्य संसाधनानां स्वहिताय स्वविकासाय च प्रयोगः। इत्यस्यैव नाम वर्तते उपनिवेशवादः। भवन्तः जानन्ति एव भारतदेशः ब्रिटिश काले तस्य देशविशेषस्य उपनिवेशः आसीत्। महोदय, अधुना वयं पश्यामः राष्ट्रवादः इति पदस्य कः अर्थः। एतादृशी राष्ट्रवादः एका विचारधारा वर्तते यत्र मातृभूमि एव सर्वोपरि वर्तते। पुनः राष्ट्र प्रति अस्माकं हृदये प्रगाढ प्रेम प्रगाढा निष्ठा पुनः प्रगाढमयी सद्भावना वर्तते। तस्यैव नाम राष्ट्रवादः वर्तते। राष्ट्रवादे स्वस्य इतिहासे स्वस्य विकासे स्वस्य संस्कृतौ अस्माकं श्रद्धा भवति, अपि च तस्यामेव संस्कृतौ श्रद्धाम् अङ्गीकृत्य धारयित्वा च सम्प्रभुतायाः राष्ट्रस्य वयम् अङ्गीकुर्मः इति एव राष्ट्रवादस्य मूलावधारणा वर्तते। महोदय, एतस्मिन् विषये तृतीयं पदम् अस्ति साम्राज्यवादः। साम्राज्यवादः अर्थात् एषा एका नीतिः वर्तते यया प्रभुत्वसम्पन्नयुक्तदेशाः राष्ट्राणि च अन्ये देशेषु स्वस्य राजनैतिकम् आर्थिकं सांस्कृतिकं वर्चस्वं च स्थापयन्ति। अर्थात वयं वक्तुं शक्नुमः यत् यथा एकः देशः वर्तते अमेरिकादेशः स्वस्य आधिपत्यं पुनः स्वस्य एकाधिकारत्वं च सर्वेषु देशेषु स्थापयति, तथैव वयं वक्तुं शक्नुमः तत्र साम्राज्यवादस्य या अवधारणा वर्तते सा अवधारणा दृष्टिगोचरी भवति। महोदय, अहं वक्तुम् इच्छामि यत् साम्राज्यवादस्य इति विषयस्य पक्षद्वयं वर्तते, एकं प्रत्यक्षम् अन्यच्च परोक्षं। प्रत्यक्षम् अर्थात् यथा अमेरिका देशस्य प्रभुत्वं पुनः रूस देशस्य आधिपत्यं सम्पूर्णे विश्वे व्याप्ता अस्ति। यदा यूक्रेन् मध्ये युद्धः जातः तर्हि सम्पूर्ण विश्वमेव भागद्वयम् अभवत्। एकस्मिन् भागे ये जनाः सन्ति ये अमेरिका देशं तत्र समर्थनं कुर्वन्ति, अन्यच्च रूसदेशं समर्थनं कुर्वन्ति। अर्थात् अमेरिका देशः पुनश्च रूसदेशः साम्राज्यवादी शक्तिः वयं तत्र वक्तुं शक्नुमः। परोक्षम् अर्थात् अस्माकं देशे पुनः सम्पूर्ण जगति सम्पूर्ण विश्वे एव सामाजिकमञ्चानि सन्ति यथा गूगल, एक्स, यूट्यूब। एतेषु सर्वेषु स्थलेषु वयं किं पश्यामः, ये एतेषां मञ्चानां निर्माणकर्तारः सन्ति ते एतेभ्यः मञ्चेभ्यः स्वस्यैव नीतीनां प्रसारं कुर्वन्ति, अत एव तत्रापि साम्राज्यवादी भावना स्थापिता भवति। मित्राणि, यदि अहम् अधुना भारतीयपरिप्रेक्ष्यं पुरस्कृत्य अङ्गीकृत्य वदामि चेत् स्वतन्त्रतानन्तरं या व्यवस्था अस्माकं देशे आगता तया साकम् एका नूतन साम्राज्यवादी संरचना अपि आगता। या व्यवस्था पुराकालिक साम्राज्यवाद अपेक्षया महत्वपूर्णा अस्ति, अर्थात् एषा व्यवस्था तस्य अपेक्षया जनकत्वेन भजते। मित्राणि, अस्माकं भारतीय स्वतन्त्रता संग्रामे अपि तादृशाः अनेक राष्ट्रवादिनः आसन् ये अस्याः मातृभूमेः राजनैतिक स्वतन्त्रतायै संघर्षं कुर्वाणः आसन्, किन्तु भारतस्य आत्मनः स्वतन्त्रतायै मौनं धारयन्तः आसन्। अत एव स्वतन्त्रतानन्तरमपि मैकौले द्वारा कथितस्य वचनस्य प्रासङ्गिकता एतस्मिन् देशे विद्यते यत् एतादृशी संरचना एतादृशी शिक्षा व्यवस्था अहं निर्माणं करिष्यामि। तया शिक्षा व्यवस्थया एते सर्वे जनाः शारीरिकरूपेण भारतीय भविष्यन्ति, किन्तु आत्मिकरूपेण एते जनाः ब्रिटिश इव एव आचरिष्यन्ति इति एव मैकोले एतस्य अवधारणा आसीत्। सा अवधारणा अधुना अपि एतस्मिन् भारतदेशे व्याप्ता अस्ति। अतः वयं वदामः साम्राज्यवादः अधुना भारते प्रभावितरूपेण वर्तते एव। मित्राणि, यतो वयम् अधुना पश्यामः साम्राज्यवादः केषु चरणेषु केषु क्षेत्रेषु प्रभावं करोति, केषु क्षेत्रेषु तस्य प्रभावः विद्यते, तर्हि वयं प्रथमे स्वीकुर्मः राजनैतिकक्षेत्रेषु। मित्राणि, यथा वयं जानीमः अस्माकं संविधानस्य निर्माणं यथा जातं तर्हि अस्माकं संविधाने अनेक तत्त्वानि सन्ति। तेषां तत्त्वानां ग्रहणं कुतः कृतः? भारतीयसंस्कृतितः कृतं वा? न, विभिन्नेभ्यः देशेभ्यः
तत्र तर्काणां विषयाणाम् एकत्रीकृत्य अस्माकं संविधानं निर्मितमस्ति। किन्तु विशेषवार्ता का अस्ति, भारतसर्वकार अधिनियम अर्थात् गवर्नमेंट ऑफ इंडिया एक्ट 1935 इतस्य एव 60% अंगं साक्षात् एव अस्माकं संविधाने स्वीकृतं वर्तते। चिन्तयन्तु मान्याः, यः अधिनियमः परतन्त्र भारते आगता, यः अधिनियमः ब्रिटिश जनैः भारतवर्षस्य जनानां शोषणाय आगता, तस्मात् एव नियमात् वयम् अस्माकम् अनेक नियमाः अस्माकं संविधाने सम्मिलिताः सन्ति। किम् अयं नूतन साम्राज्यवादः नास्ति? निश्चयेन इति नूतन साम्राज्यवादस्य एव एकं प्रतीकं वर्तते। मित्राणि, अधुना एव वयं तत्र पश्यामः यत् संसदा आईपीसी अर्थात् भारतीय दंड संहिता इत्यस्य लोपं कृत्वा अस्य स्थाने भारतीय न्याय संहिता इति स्थापिता। तेषां प्रयोजनं, तेषां ब्रिटिश जनानां प्रयोजनम् आसीत् दण्डदानम्, अस्माकं प्रयोजनमस्ति न्यायदानम् इति वैशिष्ट्यं पुनश्च भिन्नता वर्तते। किन्तु स्वतन्त्रता अनन्तरम् एतादृशी दण्डव्यवस्था चलायमाना आसीत्। एतस्मिन् नरेन्द्र मोदी महोदयेन द्वारा एव एषा व्यवस्था निरस्ता कृता। भवन्तः जानन्ति एव, वयं सर्वे अधुना लोकतन्त्रे निवसामः। लोकतन्त्रे कस्य राजः वर्तते? लोकतन्त्रे जनस्य राजः वर्तते। किन्तु महोदय, अधुना लोकतन्त्रे लोकः एव नास्ति। लोकतन्त्र इति पदेन लोक इति पदस्य एव लोपसंज्ञा जाता। अर्थात् यस्य पार्श्वे धनमस्ति, यस्य पार्श्वे बलमस्ति, यस्य पार्श्वे संसाधनमस्ति, ते एव जनाः राजनेतारूपेण अस्माकं देशे कार्यरताः भवन्ति। अर्थात् यस्य पार्श्वे बलं धनं धनबलमाध्यमेन ते जनाः मतदानेषु प्रभाविकरूपेण प्रतिभागं कुर्वन्ति। अतः एव मित्राणि, अहं वक्तुं शक्नोमि, नूनम् एते जनाः कृष्णचर्मयुक्त संयुक्ताः सन्ति, किन्तु एतेषाम् अन्ते औपनिवेशिक मानसिकता एव वर्तते। एतस्यैव नाम साम्राज्यवादः अस्ति। किमर्थं दूरं गन्तव्यं महोदय? भारतस्य स्वतन्त्रतायाः 25 वर्षाणि पूरितानि न जातानि। अस्माकं प्रधानमन्त्रिणा इन्दिरा गान्धिना अस्माकं देशे आपातकालः घोषितः। केन कारणेन एषः आपातकालः घोषितः? किं तत्र जनहिताय वा जनशोषणाय? नूनमेव जनशोषणाय। किं जातं तत्र? विपक्षनेतॄणां कारावासः, संविधानस्य मूलभूतसंरचनायां परिवर्तनम्। अतः वदामि, स्वतन्त्रता अनन्तरमपि नूतन साम्राज्यवादः एतस्मिन् देशे आसीदेव। अधुना यदि वयं सांस्कृतिक पक्षेषु वार्तां कुर्मश्चेत्, संस्कृतेः आधारभूततत्त्वं किमस्ति? संस्कृतेः आधारतत्त्वभूततत्त्वं वर्तते भाषा एव। भाषा न केवल सञ्चारस्य माध्यम, आदानप्रदानस्य माध्यम, प्रत्युत संस्कृतेः विकासे संवर्धने अपि तत्र महिमा विद्यते एव। महोदय, वयं किं चिन्तितवन्तः? यदा अस्माकं देशः स्वतन्त्रता भविष्यति तर्हि निजभाषा भविष्यति, निजव्यवस्था भविष्यति। किं प्राप्ता वा? किम् अस्माभिः निजभाषा प्राप्ता? किम् अस्माभिः निजव्यवस्था प्राप्ता? न प्राप्ता। अधुना अपि भारतस्य कृते एका भारतीय भाषा नास्ति। जनाः मन्यन्ते यत् आङ्ग्लभाषा एव उत्तर-दक्षिणयोः मध्ये तत्र सेतु इव कार्यं करोति इति अस्माकं सामर्थ्यं वर्तते वा? स्वतन्त्रो भूत्वा अपि अस्माकं सर्वेषां भारतीयानां कृते एका भाषा नास्ति। एकः कालखण्डः आसीत् मित्राणि, यत्र कश्मीर प्रान्ते आनन्दवर्धनः, मिथिला प्रदेशे वाचस्पतिमिश्रः, दक्षिण प्रदेशे मध्वाचार्यः। तेषां मातृभाषा भिन्ना अस्ति, किन्तु ते सर्वे जनाः संस्कृत भाषायां नैपुण्यं भजन्ते। अर्थात् तस्मिन् काले अपि सम्पर्कभाषारूपेण संस्कृत भाषा एव विद्यमाना आसीत्। अतः एव एनमेव विचारं मनसि विधाय अस्माकं तत्र प्रथम विधिमन्त्री द्वारा बाबा साहब अम्बेडकर द्वारा एव तस्मिन् संसदि कथिता यत् संस्कृत भाषा एव एतस्य देशस्य सम्पर्क भाषा भवतु। किन्तु एते नूतन साम्राज्यवादिनः एव किं कृतवन्तः? तस्य विचारस्य संरक्षणं न कृतवन्तः, अङ्गी न कृतवन्तः। अतः एव अस्माकं देशे अधुना पर्यन्तमपि एका सम्पर्क भाषा नास्ति। खेदेन वदामि महोदय, ते जनाः उक्तवन्तः 15 वर्षाणां कृते आङ्ग्लं स्थापयिष्यति, किन्तु अधुना तु तत् 5 वर्षं 80 वर्षं जातं। पुनः अहं चिन्तयामि एषा प्रथा चलिष्यति एव। एतस्य अन्तं कदापि भवितुं न शक्नोति। अस्माकं देशे अनेक न्यायालयाः सन्ति। तेषां न्यायालयानां का भाषा वर्तते? न्यायालयेषु केषां कृते निर्णयः भवति? भारतीय समाजस्य कृते निर्णयः भवति। किन्तु यस्यां भाषायां निर्णयाः क्रियन्ते, किं ताभिः भाषाभिः सह भारतीयाः विज्ञाः सन्ति वा? न विज्ञाः सन्ति। अतः एव किमर्थं भवान् निर्णयं ददाति? यदि येषां कृते निर्णयं करोति सः एव अवगन्तुं न शक्नोति, तर्हि निर्णयस्य कः अभिप्रायः? अतः मित्राणि, न केवल भाषा,
आचार विचार व्यवहार संस्कार एतेषु सर्वेषु पदेषु भारतीय तत्त्वं नास्ति, पाश्चात्य तत्त्वमस्ति। अहं प्रष्टुमिच्छामि किं पाश्चात्यस्य अङ्गीकरणमेव आधुनिकता वर्तते वा? नास्ति एव। यदि पाश्चात्यस्य एव अङ्गीकरणम् आधुनिकता अस्ति तर्हि तु अङ्ग्रेज शासनमेव वरमस्ति। किमर्थं भारतीयानां हस्ते एतस्य देशस्य शासनव्यवस्था वर्तते। अधुना यदि वयं सामाजिक पक्षेषु पश्यामः चेत् समाजस्य निर्माणे शिक्षा व्यवस्थायाः महती भूमिका वर्तते। किन्तु या शिक्षा व्यवस्था स्वतन्त्रतानन्तरम् अस्माकं देशे घोषिता आसीत्, वयं किं पठितवन्तः? तस्याः शिक्षा व्यवस्थायाः ये रचनाकारः आसन्, ये संयोजकाः आसन्, ये प्रयोगकाः आसन्, ते किं कृतवन्तः? ते घोषितवन्तः यत् आर्यसमाजः देशस्य बहिर्भागात् आगतः। ब्रिटिश काल प्राक् अस्माकं देशे राष्ट्रस्य अवधारणा एव नास्ति। ब्रिटिश कारणात् एव अस्माकं देशः जातः इति वयं सर्वं पठितवन्तः। मित्राणि, अधुना अस्माकं देशे राष्ट्रियशिक्षानीतिः घोषिता, यत्र भारतीयतत्त्वम् अस्ति। एतस्य राष्ट्रियशिक्षानीतिः वर्णस्य विषयस्य स्थापयित्वा अहं वक्तुम् इच्छामि यत् निश्चयेन अस्माकं देशे एका साम्राज्यवादी व्यवस्था आसीत् एव, तस्याः उन्मूलनार्थम् एषा राष्ट्रियशिक्षानीतिः अस्माकं प्रधानमन्त्रिद्वारा एतस्मिन् राष्ट्रे घोषिता अस्ति। एकम् उदाहरणं ददामि शिक्षाविषये। भारतीय परंपरायां गुरुः उन्नतस्थाने उपविशति स्म, पुनः शिष्याः भूमौ उपविश्य ज्ञानम् अर्जयन्ति स्म। किमर्थं? यतोहि उपनिषद् अस्ति खलु मित्राणि, अस्माकं देशे उपनिषद् औपनिषदिक व्यवस्था अस्ति। तस्य एकं कारणम् अस्ति। कारणं किं? ज्ञानजलधाराः गुरुमुखात् छात्रेषु आगच्छन्ति। किन्तु अधुना वयं किं पश्यामः? अधुना वयं पश्यामः यत् दूरं न गन्तव्यं मित्राणि। अधुना दिल्ली विश्वविद्यालयस्य सत्यकां भवने एव गन्तव्यं। तत्र आचार्य भूतले वर्तते, पुनः छात्राः सोपानमार्गे स्थित्वा गगने विराजमानाः सन्ति। भवन्तः चिन्तयन्तु मित्राणि, कथं ज्ञानगङ्गाधारा प्रकृतिम् उल्लङ्घयिष्यति, कथम् एषा गङ्गाधारा इतः तं प्रति गमिष्यति, गन्तुं न शक्नोति। इति एव साक्षात् रूपेण अस्माकं शिक्षास्थलेषु, अस्माकं पदे पदेषु, अस्माकं राष्ट्रस्य ग्रामे ग्रामेषु राष्ट्रवादस्य चिह्नस्य अपेक्षया साम्राज्यवादस्य बीजं वपनमस्ति, बीजस्य वृक्षस्वरूपः अपि दृश्यते। अत एव अन्तिमे अहम् इति वक्तुम् इच्छामि यत् निश्चयेन वयं सर्वे लोकतन्त्रे निवसामः, किन्तु एतस्मिन् लोकतन्त्रे भूत्वा अपि उत्तरौपनिवेशिक राष्ट्रवादः किमर्थं जनकत्वेन अस्ति इति अपि चिन्तनीयं। यतोहि तस्मिन् काले तत्र औपनिवेशिककाले वयं सर्वे तत्र विरोधं कृतवन्तः, सर्वे क्रान्तिकारिणः विरोधं कृतवन्तः। किन्तु अधुना समये या साम्राज्यवादी व्यवस्था अस्ति तस्य खण्डनं कोऽपि न करोति। वयं सहजेन सरलतया एव तस्या व्यवस्थायाः अङ्गीकुर्मः। अर्थात् अन्तिमे सारांशरूपेण निष्कर्षरूपेण अहं वच्मि यत् भारतदेशः निश्चयेन अधुना एकः उपनिवेशः नास्ति, किन्तु भारतवासिनः मस्तिष्कं नूनमेव अधुनापि साम्राज्यवादी व्यवस्थायां रतः अस्ति। अत एव आवश्यकता अस्ति पूर्णरूपेण भारतीय भवामः। अस्माकं विचारेषु, संस्कारेषु, आचारेषु, संस्कारेषु, सर्वेषु पदेषु यावत् पर्यन्तं भारतीयता दृष्टिगोचरी न भवति, वयं न वक्तुं शक्नुमः वयं लोकतन्त्रे निवसामः। भवन्तः धैर्यपूर्वक मां श्रुतवन्तः एतदर्थं धन्यवादम् अर्पयामि। पुनः नमामि, यामि, नमस्करोमि। धन्यवादाः। जय जय।